नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाट्यशास्त्रस्य सप्तमभागस्य विषये आलोचनां करिष्यामः। यतोहि प्रागेव नाट्यशास्त्रस्य षष्ठभागः अस्माभिः आलोचिताः, तथापि केचित् भागाः अवशिष्टाः आसन् इति हेतोः अद्यारभ्य सप्तमभागस्य आरम्भः क्रियते। तर्हि आयान्तु विषयारम्भं कुर्मः। स्मितहास्यः कः? यत्र गण्डप्रदेशाः अल्पाः विकसितः भवति, कटाक्षाः सौष्ठवयुक्तः भवति, दन्तपङ्क्तिः नैव दृश्यते, शब्दः नैव जायते, तादृशं हास्यं स्मितहास्यम् इति वदन्ति। यथा ईषद्विकसितैर्गण्डैः कटाक्षैः सौष्ठवान्वितैः अलक्षिताद्विजं धारमुत्तमानां स्मिताः भवेत्। हसितं किं? यत्र मुखमण्डलम् उत्फुल्लं भवति, नेत्रद्वयं विकसितं भवति, गण्डस्थलं विकसितं भवति, दन्ताः किञ्चित् लक्ष्यन्ते चेत् स एव हसितः भवति। एतौ द्वौ हास्यरसौ उत्तमानाम् एव भवतः। विहसितं किं? यत्र नेत्रगण्डस्थलद्वयमाकुञ्चितं भवति, मधुरशब्दः जायते, मध्ये मध्ये अभिनयः जायते, मुखस्य वर्णाः रक्तवर्णयुक्तः भवति, एतादृशं हास्यरसं विहसितम् इति वदन्ति। उपहसितं किं? यत्र नायिका उत्फुल्लिता भवति, नयनं वक्रदृष्टियुक्तं भवति, स्कन्ददेशाः कम्पितः जायते, मस्तकः कम्पते, एतानि एव सर्वाणि लक्षणानि उपहसितस्य भवन्ति। एतैः गुणयुक्तैः यद् भवति तदेव उपहसितम् इति वदन्ति। अत्र अधमजनानां हास्याः उक्ताः। उपहसितं किम्? अहसनस्थाने हसनम्, अश्रुपूर्णनेत्रं जातं, मस्तककम्पनं, विना कारणेन मस्तककम्पनम् उपहसितम् इति कथ्यते। अतिहसितं किम्? अश्रुपूर्णनेत्रं विकच्चस्वरयुक्तं, पार्श्वस्थाने हस्तावृतं कृत्वा हसनमेव अतिहसितम् इति उच्यते। हास्यरसस्य कस्मात् कारणात् षड्भेदाः भवन्ति। स्वसमूहाः नाम आत्मगताः, परसमूहाः नाम परगताः, नायकाः नायिका, एतेभ्यः सर्वेभ्यः भेदकारणेभ्यः षड्भागेन विभक्ताः वर्तते अयं हास्यरसः। षड्भेदान् अतिरिच्य इतोपि हास्यरसस्य कति भेदाः सन्ति? ते के? हास्यरसस्य द्वौ भेदौ भवतः। यथा स्त्रीप्रकृतिगत हास्यरसाः, पुरुषप्रकृतिगत हास्यरसाः इति। हास्यरसस्य कति अवस्थाः सन्ति? तिस्राः। हास्यरसस्य कति अवस्थाभावाः सन्ति? त्रयः। करुणरसस्य स्थायी भावः कः? शोकः। शोकः कस्य रसस्य स्थायी भावः भवति? करुणरसस्य। करुणरसस्य उत्पत्तिः केभ्यः विभावेभ्यः जायते? शापाः, क्लेशाः, विनिपाताः, प्रियजन विप्रयोगाः, विभवनाशाः,
बधः बन्धनम् उपद्रवः आघातः विपदप्राप्तिः एतेभ्यः सर्वेभ्यः विभागेभ्यः जायते करुणरसः कैः अनुभागैः करुणरसः प्रयुज्यते करुणरसस्य अभिनयः अश्रुपातः क्रन्दनं मुखशुष्कता विवर्णता शिथिलांगता निश्वासाः स्मृतिर्लोपाः एतेभ्यः सर्वेभ्यः अनुभावेभ्यः प्रयुज्यते करुणरसस्य व्यभिचारी भावाः के भवन्ति निर्वेदाः ग्लानिः चिन्ता औत्सुक्यम् आवेगाः मोहाः श्रमाः भयं विषादाः दैन्यं व्याधिः जडता अपस्माराः त्रासाः आलस्यं मरणं स्तम्भाः वेपथुः अश्रु स्वरभङ्गाः इत्यादयाः करुणरसस्य व्यभिचारी भावाः भवन्ति। अद्य एतावत्पर्यन्तं सप्तमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः अष्टमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।